श्रीमद्वाग्भवकूटेति बीजं मध्यकूटेति शक्तिः शक्तिकूटेति कीलकं श्रीललिता महात्रिपुरसुन्दरी देवता प्रीत्यर्थे जपे स्तोत्रपारायणे योगः ध्यानं सिन्दूरार्णविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीम् आपीनवक्षोरुहां पाणिभ्याम् अलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नखटस्थ रक्तचरणानां ध्यायेत् परामम्बिकाम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीं ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेम पद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां दफकनन्दां भवानी श्रीविद्यां शान्तमूर्तिं सकलसुरमुदां सर्वसम्पत्प्रदात्री सकुङ्कुमविलेपनामलिकचुम्बिकस्तूलिकां समन्दहसि ते क्षणां सशेषापाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषाम्बरां जपकुसुमभासुरां जपविधौ स्मरेदम्बिकाम्।